श्री गणेशाय नमः। अथ श्री देवी कात्यायनी स्तोत्रम्। चंद्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वंदे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखराम् सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षड्पदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परम भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षड्पदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परम भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां
कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षड्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षड्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली
विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परम भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां शगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परम भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी।
वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षट्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षट्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां
धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षट्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षट्पदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां
नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपासक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया चौभगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतिकरां षड्पदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपासक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया चौभगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां
वराभीतिकरां शगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहस्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कामबीजजपसंस्तुतां काङ्कारहर्षिणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी